भवानी अष्टकस्तोत्र गणेशाय नमः न तातो न माता न बन्धोर्न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न विद्या न वृत्तिर्मयै च गतिस्त्वं गतिस्त्वं त्वमे का भवानी भवाब्धावपारे महादुःखभीरुः पपातप्रकामि प्रलोभे प्रमत्ता कुसंसारपाशप्रबुद्धा सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी न जानामि दानं न च ध्यानयोगम् न जानामि तन्त्रम् न च स्तोत्रमन्त्रम् न जानामि पूजाम् न च न्यासयोगम् गतिस्त्वम् गतिस्त्वम् त्वमेका भवानी न जानामि पुण्यम् न जानामि तीर्थम् न जानामि मुक्तिम् लयम् वा कदाचित् न जानामि भक्तिम् व्रतम् वा पिमातः गतिस्त्वं गतिस्त्वं त्वमेका भवानी कुकर्मी कुसङ्गि कुबुद्धिः कुदासः कुलाचारहीनः कदाचारलीनः कुदृष्टिः कुवाक्यप्रबन्धा सदाहम् गतिस्त्वं गतिस्त्वं त्वमेका भवानी प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत्सदाहं शरण्ये गतिस्त्वम् गतिस्त्वं, गतिस्त्वं त्वमेका भवानि विवादे विषादे प्रमोदे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा माम् प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानि अनाथो दरिद्रो जरारोगयुक्तो महाक्षीण महाक्षीणदीनः सदा जाड्यवक्रः विपत्तौ प्रविष्टः प्रनष्टः सदाहम् गतिस्त्वम् गतिस्त्वम् त्वमेका भवानी गतिस्त्वम् गतिस्त्वम् त्वमेका भवानी गतिस्त्वम् गतिस्त्वम् त्वमेका भवानी